gimana Pak?
देवी जुजुषाणा कृता शीर्ष
शक्मान्नो वाचमुषते शृणोतु जुष्टो वाचो भूया संजुष्टो वाचस्पतये देवि वाक् यद्वाचो मधुमत्तस्मिन् माधा स्वाहा सरस्वत्यै श्रीसरस्वत्यै नमः वाचमदनयन्त्रदेवाः तां विश्वरूपाः पशवो वदन्ते सा नो मन्द्रे शमोर्जं दुहाना धेनुर्वागस्मानुपतुर्दुतैतो यत्त्वा वदन्ति विचेतनानि राष्ट्रे देवानां निशसादमन्त्रा सहस्रभोर्जं दुदुहे पयागुंसे वस्विलस्याः परमञ्जगाम अनन्तानन्तादधिर्विहामहे यस्यां देवा अदधुर्भोजनानि एकाक्षराणि विपदातुं षट्पदां च वाचं देवा उपजीवन्ति विश्वे वाचं देवा उपजीवन्ति विश्वे वाचं गन्धर्वाः पशवो मनुष्याः वाजीमा विश्वा भुवनान्यर्पिता सा नो हवन्युषतामिन्द्रपत्नी वागक्षरं प्रथमजातस्य वेदानां मातामृतस्य नाभिः सा नो जुषाणोपयज्ञमागात् अवन्ते देवी सुहवामेतस्तु या विषयो मन्त्रजुरो मनीषिणः अन्वे सन्देवास्तवदाश्रयेण मां देवीं वाचं भविषानिलाभे सा नो ददातु
धनदायी महाधने धनं मे लभतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रवरं धान्यम् अस्यश्वाभिरतं प्रजानां भवसि माता आयुष्मं करोतु माम् सुनवामसो मम रामी यतो निदः निवेदः सदः पर्षदि दुर्गाणि विश्वाधावेव सिन्धुर्याभ्यग्नि तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पालयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पृथ्वे बहुला न कुर्वे भवातोकायतनयाय शल्यो विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृहाणोऽस्माकं भोज्यमिता तनूनाम् कृतराजितकुंसहमानमुग्रमग्निगुम्भुवेम परमात् सदस्तात् सदःपर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्नि रत्नोषिकमेभ्यो अध्वरेषु सनाच्चहो नागम्यश्च सत्सि वाञ्छाग्ने तनुवं विप्रयस्मात्मं यज्ञतो भगमाय जस्ता त्वो भृत्युश्च परिशोधिषित्तं
ಕಟ್ಟೆ ಪೂಜೆಯನ್ನ ಮಾಡಿಸಿರ್ತಕ್ಕಂಥ ಭಕ್ತಾದಿಗಳು ಪ್ರಸಾದವನ್ನ ಕಟ್ಟೆಯ ಬಲಿಯಿಂದ ಪಡ್ಕೊಳ್ಬೇಕಾಗಿ ವಿನಂತಿಸ್ತಾ ಇದ್ದೇವೆ. ಕಟ್ಟೆ ಪೂಜೆಯನ್ನ ಮಾಡಿಸಿರ್ತಕ್ಕಂಥ ಭಕ್ತಾದಿಗಳು ಪ್ರಸಾದವನ್ನ ಕಟ್ಟೆಯ ಬಳಿಯಿಂದ ಪಡ್ಕೊಳ್ಬೇಕಾಗಿ ವಿನಂತಿಯನ್ನು ಮಾಡಿಕೊಳ್ತಾ ಇದ್ದೇವೆ. ಕಟ್ಟೆ ಪೂಜೆ ಮಲ್ಪಾಯಿನ ಭಕ್ತಾದಿಗಳು ದೇವರ ಪ್ರಸಾದನ ಕಟ್ಟೆ ತಲುಪಬಹುದು ದೇತೋಡು ಬಂದು ಕೇಳುವುದಿಲ್ಲ. ಕಟ್ಟೆ ಪೂಜೆ ಮಲ್ಪಾಯಿನ ಭಕ್ತಾದಿಗಳು ಪ್ರಸಾದನ ಕಟ್ಟೆ ಪೂಜೆ ಕೈತಲ ದೇತೋಡು ಬಂದು ಕೇಳುವುದಿಲ್ಲ.
ಇದೀಗ ಅಶ್ವತ್ಥ ಕಟ್ಟೆ ಪೂಜೆ
ಈ ಮಾಲಿಂಗೇಶ್ವರ ಜಾಸ್ತಿ ಇತ್ತು हमारा
ದೂರ ದೂರ ಕೊನಪೇರಿತೀನಿ ಈಗ ಗೋಣಿಗೆ ಮಾಡೋದು
ఇంచి వాళ్ళ ఎంత ముందు తినే Go. Hi.
Kira-kira